दुर्गा तारयसे दुर्गे तत्त्वम् दुर्गा स्मृता जनैः कान्तारेष्वसन्नासं मग्नानं च मकार्णवे धन्युभिर्वानिरुद्धानं शुभं गतिः परमानृणां जलप्रतरणे चैव कान्तारेष्वटमीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिः श्रीधृतिः सिद्धिर्विद्या सन्ततिर्मतिः संध्या रात्रिः प्रभा निद्रा ज्योत्स्ना कान्तिः क्षमादया नृणां च बन्धनं मोहं पुत्रनाशं धनक्षयं व्याधिं मृत्युं भयं चैव पूजिता नाशेदुष्येति सोऽहं राज्यात् परिभ्रष्टः शरणं त्वां प्रपन्नवान् రాజ్యభ్రష్టుడైన ధర్మరాజు దుర్గాదేవిని శుభములు కురిపించమని ఈ విధముగా శరణుజొచ్చినారు.